આપ સૌને મારા જય શ્રી કૃષ્ણ યુટ્યુબ ચેનલ વ્રત કથાઓમાં આપનું સ્વાગત છે આજે આપણે આ વિડીયોમાં ગૌ માતાના એકસો ને આઠ નામ એટલે કે ગો અષ્ટોતર નામાવલીનો જાપ કરીશું ઓ કપિલા નમઃ ઓ ગૌતમી નમઃ ઓ સુરભી નમ ઓ ગોમતી નમઃ ॐ नन्दनी नमः ॐ श नमः ॐ वैष्णवी नमः ॐ मङ्गला नमः ॐ श नमः ॐ महादेवी नमः ॐ सिन्धु अवतरणी नमः ॐ सरस्वती नमः ॐ त्रिवेणी नमः ॐ लक्ष्मी नमः ॐ गौरी नमः ॐ वैदही नमः ॐ अन्पुर्णा नमः ॐ कौशल्या नमः ॐ देवकी नमः ॐ गोपालिनी नमः ॐ कामधेनू नमः ॐ आदिति नमः ॐ महेश्वरी नमः ॐ गोदावरी नमः ॐ जगदम्बा नमः ॐ वैजयन्ती नमः ॐ रेवती नमः ॐ शती नमः ॐ भारती नमः ॐ त्रिविदा नमः ॐ गङ्गा नमः ॐ यमुना नमः ॐ नमः ॐ राधा नमः ॐ मोक्षदा नमः ॐ उत्तरा नमः ॐ अवदा नमः ॐ ब्रजेश्वरी नमः ॐ गोपेश्वरी नमः ॐ कल्याणी नमः ॐ ॐ विद्या नमः ॐ ज्ञानेश्वरी नमः ॐ कालिन्दीं नमः ॐ प्रकृति नमः मरुन्दन्ती नमः ॐ ृन्दा नमः ॐ गिरिजा नमः ॐ मनोरणी नमः ॐ सन्ध्या नमः ॐ ललिता नमः ॐ रश्मि नमः ॐ ज्वाला नमः ॐ तुलसी नमः ॐ मल्लिका नमः ॐ कमला नमः ॐ योगेश्वरी नमः ॐ नारायणी नमः ॐ शिवा नमः ॐ गीता नमः ॐ नवनीता नमः ॐ अमृतामरो नमः ॐ स्वाहा नमः ॐ धनया नमः ॐ ॐकारश्वरी नमः ॐ सिद्धेश्वरी नमः ॐ नमः ॐ रुद्रेश्वरी नमः ॐ रोहिणी नमः ॐ दुर्गा नमः ॐ दुर्वा नमः ॐ नमः ॐ रमा नमः ॐ मोहनेश्वरी नमः ॐ पवित्रा नमः ॐ शताक्षी नमः ॐ परिक्रमा नमः ॐ पितरेश्वरी नमः ॐ हर्षिद्धी नमः ॐ मणि नमः ॐ अञ्जना नमः ॐ धरणी नमः ॐ विन्द्या नमः ॐ नवदा नमः ॐ वारुणी नमः ॐ स्रुवणा नमः ॐ रजता नमः ॐ यशस्वनी नमः ॐ देवश्वरी नमः ॐ ऋषभा नमः ॐ पावनी नमः ॐ सुप्रभा नमः ॐ वागेश्वरी नमः ॐ मनुषा नमः ॐ शाण्डिली नमः ॐ वेणी नमः ॐ गरुडा नमः ॐ त्रिकुटा नमः ॐ नमः ॐ नमः ॐ शीतला नमः ॐ गायत्री नमः ॐ कश्यपा नमः ॐ कृतिका नमः ॐ नमः हूणानः ભક્તા નમઃ ઓમ ભક્તિ નમઃ ઓમ ત્વરિતા નમઃ જય હો ગાય માતા તેમ વ્રત કથાઓ તરફથી આપ સૌને પવિત્ર શ્રાવણ માસની શુભકામનાઓ પવિત્ર શ્રાવણ માસમાં ભગવાન શિવની આરાધના માટેના વિવિધ વિડીયો તેમજ શ્રાવણ માસમાં આવનાર બધા જ વ્રતોની વિધિ વાર્તા આરતી વગેરે અમારી ચેનલ વ્રત કથાઓ પર ગુજરાતી ભાષામાં ઉપલબ્ધ રહેશે આવા ભક્તિભર્યા વિડીયો માટે અમારી ચેનલ વ્રત કથાઓને સબસ્ક્રાઈબ કરો અને બે ને પ્રેસ કરો જેથી અમારા વિડીયોની જાણકારી તમને મળતી રહે